श्रीकृष्णप्रेमि महाप्रभुना प्रणीतः भक्तरत्नावलिः श्रीगुरुध्यानम् मोहान्तकारादिनिवर्तकाभ्यां मोक्षादिसर्वार्थविदायकाभ्याम् अनाश्रिताकर्षणतत्पराभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् वात्सल्यसम्पूरितलालनेन प्रेमामृतास्वादनपालनेन निर्व्याजनिर्मोहकृपारसेन गुरुत्तमो मे जननीव भाति उत्थापयन् मां पतितं भवाब्दौ मुहुर्मुहुर्माम् अवलोकयंश्च आज्ञापयन् मां विहिते विधौ च रक्षत्ययं मां पितृवद्गुरुर्मे संसारसिन्धौ पतितं भ्रमन्तं भयाकुलं रक्षकमाह्वयन्तं मां पादुकामहाकरुणापयोधिः पादावलम्बं प्रददौ गुरुर्मे न मे योगो न मे ज्ञानं न मे यज्ञव्रतादयः सत्यं सत्यं पुनः सत्यं गुरुमेव गतिर्मम